हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः 18 दिनम्। अत्र एकवारं गतकक्ष्यायाः संक्षेपं दृष्ट्वा वयम् अग्रे सरामः। तत्र अर्जुनस्य श्लोकान् वयं पश्यन्तः स्मः। तत्र पञ्चश्लोकान् अर्जुनः वदति, इत्युक्ते पञ्चश्लोकाः अर्जुनस्य भवन्ति। तत्र चतुरः श्लोकान् वयं समापितवन्तः, कार्पण्यदोषोपहतस्वभावः इत्येतावत्पर्यन्तम्। अर्जुनस्य शरणागतिः तत्र दृश्यते। अत्र अर्जुनः शरणागतः भवति। कीदृशः अर्जुनः इति चेत् तत्र कार्पण्यदोषेण उपहतस्वभावः अर्जुनः तथा धर्मसम्मूढचेताः अर्जुनः च तत्र शरणागतः भवति कृष्णे। अतः कृष्णं प्रति पुनः सः शरणागतिं प्राप्य तत्र पुनः वदति, यत् श्रेयः भवति मम अथवा अस्माकं तद् निश्चितं ब्रूहि वद इति सः शरणागतिं करोति। तत्र निश्चितं नाम निश्चितं श्रेयः तथा निश्चितं ब्रूहि एवं निश्चितम् इत्येतद् उभयत्र अन्वयं प्राप्नोति। यद् शास्त्रानुगुणं परमं भवति, श्रेयः भवति, तद् निश्चितं भवति शास्त्रेण, तादृशं श्रेयः वदतु इति अर्थः। तथा भवान् निर्णयं कृत्वा मह्यम् एकं वदतु, एकम् उपायं वदतु, तदेव श्रेयस्करं भवतु, तथा सः अर्जुनः वदति। पुनः सः वदति, अहं भवतः अथवा तव शिष्यः अस्मि, अहम् अधुना त्वयि प्रपन्नः अस्मि, तादृशं मां शाधि इति सः अर्जुनः वदति। अत्र सरलः एव श्लोकः। तत्र पुनः कार्पण्य इत्यस्य अर्थं वयं दृष्टवन्तः। इत्युक्ते अदाता कृपणः इति उच्यते अस्मिन् लोके। तथा परलोके इत्युक्ते अत्र शास्त्रे, परलोके न, शास्त्रे यः आत्मज्ञानं विना अस्मात् लोकात् प्रैति सः कृपणः इति शास्त्रे उच्यते। अतः तादृशः अस्ति अर्जुनः। अत्र अस्मिन् लोके इत्यत्र कथं भवति, अत्र एते जनाः सर्वेपि मम जनाः, तान् त्यक्तुम् अथवा तान् विहाय जीवनं कर्तुं न शक्नोमि इत्यत्र तस्य कृपणत्वं दृश्यते, इत्युक्ते तस्य कार्पण्यं दृश्यते। तथा तस्य आत्मज्ञानम् अधुना न विद्यते इत्यनेन अर्थेन तत्र पुनः सः कृपणः एव भवति। अतः तादृश कार्पण्यदोषेण तस्य स्वभावः उपहतः अस्ति इति तत्र दृष्टम्। तथा धर्मसम्मूढचेताः इत्यत्रापि धर्माधर्म विवेकशून्यत्वं तत्र बोध्यते। तेन तस्य चेतः सम्मूढं वर्तते इत्यपि दृष्टम् अस्माभिः। अस्तु, तावानेव विचारः तत्र दृष्टः अस्माभिः। अधुना वयम् अग्रे किञ्चित् सरामः। अत्र वस्तुतः एते चत्वारः श्लोकाः सन्ति, तत्र भिन्न वृत्तम् अस्ति इत्यपि वयं दृष्टं। तत्र अन्तिमः श्लोकः तथा अर्जुनस्य अपि अन्तिमः श्लोकः अस्मिन् भागे। अत्र द्वितीयाध्यायस्य 8मः श्लोकः। न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम्। अत्र पदच्छेदः। न हि प्रपश्यामि मम अपनुद्यात् यत् शोकम् उच्छोषणम् इन्द्रियाणाम् अवाप्य भूमौ असपत्नं ऋद्धं राज्यं सुराणाम् अपि च आधिपत्यम्।
अत्र सन्धिं पश्यामश्चेत् ममापनुद्यात् इत्यत्र सवर्णदीर्घसन्धिः, पुनः यच्छोकम् इत्यत्र यत् प्लस् शोकं तत्र शुत्वसन्धिः तथा छत्वसन्धिश्च भवति। भूमावसपत्नमृद्धं तत्र भूमावसपत्नं तत्र अवादेशः दृश्यते, क्षम्यताम्, आवादेशः दृश्यते, तत्र यान्तावान्त आदेशसन्धिः। पुनः राज्यं सुराणां तत्र अनुस्वारसन्धिः। अनन्तरं छाधिपत्यम् इत्यत्र सवर्णदीर्घसन्धिः, अयं सन्धिविचारः। अनन्तरम् अग्रे पदपरिचयं पश्यामः। तत्र प्रपश्यामि इत्येतत् दृष्टातोः प्रा उपसर्गपूर्वकः उत्तमपुरुष एकवचनान्तं रूपं वर्तमानकाले लट्लकारे। ततः परम् अपनुद्यात् इति लिङ्लकाररूपम्। अनन्तरम् असपत्नम् इत्यत्र पुनः बहुव्रीहि समासः, नै बहुव्रीहि समासः भवति। इत्युक्ते सपत्नः नास्ति यस्य, इत्युक्ते अविद्यमानः सपत्नः यस्य सः इति असपत्नः, इत्युक्ते यस्य सः असपत्नः यस्य तत् असपत्नम्। अत्र असपत्नम् इत्येतत् राज्यस्य विशेषणं भवति, अतः नपुंसकलिङ्गे असपत्नम्। ततः परम् आधिपत्यम् इत्येतत् तद्धितान्तपदं वर्तते। अधिपति अधिपतिः इत्यस्य भावः आधिपत्यम् इति उच्यते। इत्युक्ते अधिपतित्वम् आधिपत्यम्, लीडर्शिप् लार्ड्शिप् तथा अर्थः भवति। अनन्तरम् अत्र उच्छोषणम् इत्येतत् शोकम् इत्यस्य विशेषणं भवति। पुनः अत्र ल्युट् प्रत्ययः अस्ति। अयं ल्युट् प्रत्ययः कर्त्रार्थे भवति, इत्युक्ते उच्छोषकम् इत्यस्मिन् अर्थे अत्र उच्छोषणम् इति प्रयुक्तम्। एतत् शोकम् इत्यस्य विशेषणं भवति। अस्तु, इत्युक्ते शोकं कीदृशः शोकः वर्तते इति चेत् सः शोकः इन्द्रियाणाम् उच्छोषकः अस्ति इत्यस्मिन् अर्थे तत्र इन्द्रियाणाम् उच्छोषणं शोकम् इति तत्र अन्वयः। अस्तु, अत्र पुनः प्रपश्यामि इत्यत्र वस्तुतः अर्थः नेत्रैः अथवा नेत्राभ्यां यत् गृह्यते, इत्युक्ते यद् गृह्यते इत्युक्ते यद् गृहीतं भवति अथवा यत् या क्रिया क्रियते ग्रहणार्थं, सा क्रिया अत्र दृष्टातुना उच्यते इति ज्ञायते। परन्तु अत्र सामान्यतया शास्त्रे तु पश्यति, शृणोति, जिघ्राति, आस्वादयति, स्पृशति इत्येतेषाम्, इत्युक्ते इन्द्रियाणां क्रियाः याः सन्ति तासां भिन्न अर्थकत्वं भवति। कथमिति चेत् तत्र ज्ञानजनकत्वमपि तत्र अर्थः भवति। अत्र पश्यति इत्यस्य अर्थः वस्तुतः ज्ञानं प्राप्नोति इति तत्र अर्थः। पश्यामि इत्यत्र ज्ञानं प्राप्नोमि इत्यस्मिन् अर्थे तत्र पश्यामि। अत्र वस्तुतः शृणोमि, पश्यामि इत्यस्य अर्थः वस्तुतः ज्ञानं प्राप्नोमि इत्येव तत्र अर्थः भवति अस्मिन् शास्त्रे। अतः न हि प्रपश्यामि इत्यत्र न हि जानामि इति तत्र वस्तुतः अर्थः। अस्तु, इदानीम् अन्वयं पश्यामः। अत्र अन्वयः सरलः एव दृश्यते। अत्र क्रियापदं तु प्रपश्यामि, अहं प्रपश्यामि, अहं न हि प्रपश्यामि, ऐ एम् नाट् सीइङ्ग्, इत्युक्ते ऐ डोण्ट् नो इति अर्थः। अहं न जानामि। किं न जानामि, अत्र तत् कर्म तद् अहं न जानामि। तत् इति इत्येतत्
तत्र अध्याहारः भवति तदहं न जानामि। किम् अहं न जानामि इति पृच्छामश्चेत् येन अथवा यत् मम इन्द्रियाणाम् यत् मम शोकम् अपनुद्यात् तदहं न पश्यामि। यत् मम शोकम् अपनुद्यात् नाम निवारयेत्, यत् मम शोकं निवारयेत् तदहं न पश्यामि। कीदृशं शोकं सः अनुभवति? इन्द्रियाणाम् उच्छोषणं शोकं सः अनुभवति। अत्र इन्द्रियाणाम् उच्छोषणं नाम अत्र दहनम् इति अर्थः, अथवा उच्छोषणम् इत्यस्य ड्रै इत्यपि अर्थः भवति। ड्रैयिङ्ग् इति अर्थः भवति। इत्युक्ते इन्द्रियाणि कार्यं न कुर्वन्ति इत्यस्मिन् अर्थे अपि तत्र उच्छोषणम् इति भवति। अथवा इन्द्रियाणि दहन्ति इत्युक्ते देयर् सन्तापं कुर्वन्ति इत्यस्मिन् अर्थे अपि उच्छोषणं भवति। तथा ड्रैयिङ्ग् इत्यपि तत्र अर्थः भवति। अतः इन्द्रियाणाम् उच्छोषणं कुर्वन्तं शोकं यद् अस्ति, शोकं एतद् यद् अपनुद्यात् तदहं न पश्यामि. One which removes the shoka, I'm not seeing that. I'm not seeing that one which removes the shoka. So तथा अर्थः भवति. कस्य शोकः? मम शोकम्, अतः मम इन्द्रियाणाम् उच्छोषणं शोकं यद् अपनुद्यात् तत् कर्म अहं न पश्यामि, अहं न प्रपश्यामि इति तत्र क्रमः। अत्र पुनः कीदृशः मम, अत्र कीदृशस्य मम इति पृच्छामश्चेत् अत्र एतत् सर्वं प्राप्यापि स्थितस्य मम, किं सर्वम्? अत्र राज्यं तथा आधिपत्यं च प्राप्य स्थितस्य मम एतद् मम शोकं यद् अपनुद्यात् तदहं न पश्यामि. Even after acquiring the rajyam and lordship, the adhipatyam, even then I don't see anything which can remove my sorrow. So तथा अर्थः भवति. पुनः अत्र राज्यम् इत्यस्य वस्तुतः विशेषणद्वयं तत्र दृश्यते. असपत्नं राज्यं, ऋद्धं राज्यम्. असपत्नम् अत्र सपत्न इत्यस्य अर्थः शत्रुः इति अर्थः. असपत्नं नाम यस्य राज्यस्य शत्रुः न भवति तद् राज्यम् असपत्नं राज्यम्. A kingdom which does not have any enemies. And ऋद्धं राज्यम्, ऋद्धं प्रवृद्धम् इति अर्थः तत्र. Very wealthy or very matured and wealthy kingdom. तद् महत् इत्येतत् पुनः अत्र नास्ति मन्ये, अत्र नास्ति, अत्र महत् इत्येतत् तत्र अध्याहारः भवति. अस्तु, अत्र भूमौ राज्यम्. In this world, even after getting the rajyam, which is very wealthy and it does not have any enemies, even then I don't see anything which will remove my sorrow. So तथा अर्थः भवति. अत्र पुनः न केवलं राज्यं, पुनः आधिपत्यं च अवाप्य. अवाप्य इत्यस्य अर्थः प्राप्य इति अर्थः भवति. अत्र आधिपत्यम्, अधिपतित्वं, ए लॉर्डशिप तथा इत्युक्ते कस्य आधिपत्यम्? अत्र सुराणामपि आधिपत्यम्, अत्र देवानां सुराणामपि आधिपत्यम् इति. अत्र इत्युक्ते परलोके यदि देवानामपि यदि अहम् अधिपतिः भवामि, अत्र अधिपतिः, देवानाम् अधिपतिः वस्तुतः इन्द्रः भवति. यदि अहं देवेन्द्रः अपि भवामि, अथवा अहं यदि भूमौ समृद्धं महत् असपत्नं राज्यमपि प्राप्नोमि, तथापि अहं किमपि न पश्यामि येन मम शोकः निवार्येत.
सो तथा अर्थः भवति। अत्र पुनः अयं सरलः अर्थः। अत्र कथं तत्र किमर्थम् अयं श्लोकः इति चेत् अत्र पूर्वतनश्लोके एव अर्जुनस्य शरणागतिः दृष्टा। ततः परं पुनः अस्मिन् श्लोके सः किं वक्तुम् इच्छति इति चेत् शरणागतः अर्जुनः अर्जुनं प्रति कृष्णं प्रति वदति। पूर्वतनश्लोके एव सः पृष्टवान् अहं यत् श्रेयः भवति अहं तद् नाहं ज्ञातुम् इच्छामि, परन्तु अधुना यद्यद् श्रेयः न भवति इत्यपि अहं जानामि इति सूचयितुम् अयं श्लोकः। इत्युक्ते येन मम शोकः न निवार्यते तन्नाम यद्यत् सर्वं मम शोकनिवारणार्थम् उपायः न भवति तदहं जानामि। अधुना भवान् मम शोकनिवारणार्थम् एकं सम्यक् उपायमेकं वदतु इति तत्र वस्तुतः तात्पर्यम्। अत्र पुनः येन तस्य शोकः न निवार्यते इत्यत्र सः वदति। इत्युक्ते यद्यत् सर्वं शोकनिवारणे कार्यं न कुर्यात् तदत्र किम् उक्तम्? अत्र यदि राज्यं सम्पूर्ण भूम्याः सम्पूर्णं राज्यं प्राप्तम्, अत्र राज्ये प्राप्ते अपि तत्र शोकः भवितुम् अर्हति। कथं? राज्ये यदि समृद्धत्वं न भवति अथवा कलहः तथा राज्ये भवति चेदपि तत्र शोकः एव भवति राज्ञः। यदि तत्र ऋद्धं राज्यं भवति, तत्र सर्वे जनाः सुखिनः सन्ति, आनन्देन सन्ति इति चिन्तयामः चेत् तदानीं ऋद्धं राज्यं भवति। तत् प्राप्य अपि कदाचित् शोकः भवति। कथं भवति? प्रायशः अन्य शत्रुः कश्चन आगत्य राज्य आक्रमणं कर्तुम् उद्यमं कुर्यात्। तदानीं पुनः अत्र तादृशं राज्यम् अस्ति यस्य शत्रुः अपि नास्ति। अतः अन्ते अपि न कोऽपि क्लेशः, अतः राज्यस्य बहिः अपि न कोऽपि क्लेशः। अतः बहिः न कोऽपि शत्रुः वर्तते राज्यस्य, तथा राज्यस्य अन्ते अपि सर्वे जनाः सुखिनः सन्ति, यतः तद् ऋद्धं राज्यं वर्तते। तादृशं राज्यं भूमौ प्राप्य, इत्युक्ते भूमौ तादृशं राज्यं प्राप्य तथापि अहं मम शोकः न निर्गच्छेत्। इत्युक्ते भूमौ यत् किमपि अस्ति तेन मम शोकः न निवार्यते। अत्र उपशान्तिम् शोकस्य उपरतिः न भवति इति तस्य भावः। अस्तु, अस्मिन् लोके तथा भवति, तर्हि परलोके किमपि तत्र शोकनिवारणार्थम् अस्ति वा इति पृच्छामः चेत् तत्र पुनः सः वदति, यदि अहं सुराणाम् आधिपत्यमपि प्राप्नोमि, इत्युक्ते सुराणाम् अधिपतिः यदि अहं भवामि, तदानीमपि मम शोकः न गच्छेत्, यतः तत्रापि शोकनिवारणार्थं किमपि नास्ति मम कृते। अतः भूमौ वा तथा परलोके वा मम शोकनिवारणार्थं किमपि नास्ति। अतः एतत् सर्वं मम उपायः नास्ति शोकनिवारणार्थम्। अतः भवान् अन्यदेकम् उपायं वदतु, तेन मम शोकः निवार्यते, तदेव श्रेयस्करमपि भवेत् इति तस्य अत्र अस्य श्लोकस्य आशयः। Thank you for watching this video. If you have any feedback or suggestions, you can fill in the feedback form in the description. If you have any comments or if you have any questions, you can post them in the comment section below. If you like this session, like this video and share this video with your friends and interested people. And please subscribe to this channel Sanskrit.today to watch more videos like this. धन्यवादः। वयं पुनः मिलिष्यामः।